विग्रहम् याज्ञवल्क्यं मुनिश्रेष्ठं जिष्णुं हरिहरप्रभम् जितेन्द्रियं जितक्रोधं सदा ध्यानपरायणम् आनन्दनिलयं वन्दे योगानन्दमुनीश्वरम् प्रणम्याद्यं दिनमणि योगीश्वर शिरोमणिम् सर्वज्ञेयाद्यवल्क्यं तच्छिष्यं कात्यायनं मुनिम् वेदान्तवेद्यं सकलागमद्यं दया सदा सिन्धुमनन्तरूपम् श्रीयाद्यवल्क्यं परिपूर्णतन्त्रं श्रीमद्गुरुं नित्यमहं नमामि। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। स्वाग्नऋतवो वर्धयन्तु संवत्सरा वृषयो यानि सद्या सन्दिव्येनादीतिः रोचनेन विश्वा आभाहि प्रतिशश्चतस्रः सञ्चेद्यस्वाग्ने प्रजाबोधयै नमुच्चातिष्ठमहते सौभागाय आचारिषदुपसत्ताते अग्ने ब्रह्माणस्ते यशसः सन्तु मान्ये वामग्ने वृणते ब्राह्मणा इमे शिवो अग्ने संवराणे भवानः सपत्नः नो अभिमदिजिच्चस्वे गये जागृह्य प्रायुच्छन् दैवाग्ने अभिधारया रयिमात्वानि क्रन्पूर्वजितो निकारिणाः शत्रमग्ने सुयमामस्तु तुभ्यामुपसन्ता वर्धतान्ते अनिष्टुतः शत्रेणाग्ने स्वायुस्सग्राभस्वमित्रेणाग्ने मित्रधेये यतस्वा दातानां मध्यमस्था ये धीराज्ञामग्ने विहव्यो दीदिः अतिनिहो अतिश्रितोऽत्यचित्तिमध्यरादिमग्ने विश्वाह्यग्ने दुरिता सहस्वाधा स्मभ्यग्नो सह वीरग्नो रयिन्दाः अनादृश्यो जातवेदा अनिष्कृतो विराडग्ने क्षत्रवृत्तिः विश्वा आशाः प्रमुञ्चन्मानुषीर्भियः शिवाभिरद्य परिपाहिनो वृथे बृहस्पते सवितर्गोधयैरग्नो सग्नो शीतं चित्सन्तराग्नो सग्नो शीशाधी वर्धयैनं महते सौभागाय विश्वाय नमनुमदन्तु देवाः अमुत्रभूयादधयद्यमस्य बृहस्पते अभिषस्तेरमुञ्चः प्रदद्यौ हतामश्विना मृत्युमस्माद्देवानामग्ने विषजाशचीभिः उद्वयन्तमासस्परिस्वः पश्यन्त उत्तारम् देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् ऊर्ध्वा अस्य समिधो भवन्त्यूर्ध्वा शुक्रा शोचीगुष्यग्नेः विमत्तामासु प्रतीकस्य सूरोः नूनपादसूरो विश्ववेदा देवो देवेषु देवः अथो आनक्तु मध्वा घृतेन मध्वा यज्ञन्नक्षसे प्रीणानो नराशग्मुसो अग्ने सुहृद्देवः साविता विश्ववारः छायमेति शवासा घृतेनेणानो वह्निर्नमासा अग्निगुसृजो अध्वरेषु प्रयत्सु सयक्षदस्य महिमानमग्ने सैर्मन्द्रासु प्रयसाः
सृष्टेतिष्ठो वसुधा कामश्च वारो देवीरन्वस्य विश्वे व्रतादादन्ते अग्नेः रुव्यचा सोधां नापत्यामानाः ते अस्य योषाणे दिव्येन योना उषासा इमै यज्ञमावतामध्वरन्नाः दैव्या होतारा ऊर्ध्वमध्वरन्नोऽग्नेर्जिह्वामपि गृह्णीतम् तन्न सृष्टिम् विश्वो देवीर्बर्हिरेदग्मुसा तन्त्रिया सरस्वती भारती मही गृह्णाना तन्नस्तुरीपमद्भूतं पुरुक्षुद्वष्टा सुवीरम् रायस्पोषं शिष्यातुना भीमस्मे वनस्पते वासुचारणानस्मना देवेषु अग्निर्हव्यघोषामितासूदयाति अग्ने स्वाहा कृणुहि जातवेद इन्द्राय हव्यम् विश्वे देवा हविरिदञ्जूषन्ताम् ॐ विश्वानि देवा सवितः दुहितानीति दुहितानि परा सुपा यत भद्रं तत नः आ सुपा भक्तारमिति विभक्तारम् अवामहे वसोः चित्रस्य राधासः सवितारम् नृचक्षासमिति नृचक्षासम् ब्रह्माणे ब्राह्मणम् क्षत्राय राजन्यम् मरुद्भ्य इति मरुताभ्यः वैश्यम् तपासे शूद्रं तमासे तस्कारं नारकाय वीरहणं वीरहनमिति वीरहनं पाप्मने क्लीवम् आक्रयाय इत्याक्रयायै योगूं कामाय उक्कुश्चलूम् अतिकृष्टायेत्यतिकृष्टाय मागधं वृत्ताय सूतं गीताय शैलूषं धर्माय सभाचरमिति सभाचरं नरिष्ठायै भीमलं नर्माय रेभम् असाय कारिम् आनन्दायेत्यानन्दाय स्त्रीशखं स्त्रीशखमिति स्त्रीशखं प्रमद इति प्रमदे कुमारी पुत्रमिति कुमारी पुत्रं मेधायै रथकारमिति रथकारं धैर्याय तक्षाणं तपासे कौलालं मायायै कर्मारं रूपाय मणिकारमिति मणिकारं शुभे वपं शरव्यायै इषुकारमिति इषुकारं वेत्यै धनुष्कारं धनुःकारमिति धनुःकारं कर्माणे ज्याकारमिति ज्याकारं दिष्टाय रज्जुसर्जमिति रज्जुसर्जं मृत्यवे मृगयुमिति मृगयुम् अन्ताकाय श्वनिनमिति श्वनिनं नदीभ्यः औन्दिष्टं वृक्षिकाभ्यः नैषादं नैषादमिति नैषादं पुरुषव्याघ्रायेति पुरुषव्याघ्राय दुर्मदमिति दुःमदं गन्धर्वाप्सरोभ्य इति गन्धर्वाप्सरः भ्यः प्रात्यं प्रयुक्त इति प्रयुक्तभ्यः
उन्मत्तमित्युत मत्तम् सर्पदेवजनेभ्यैति सर्पदेवजनेभ्यः अप्रातिपदमित्यप्रातिपदम् अयेभ्यः इतवम् ईयदायै अकीतवम् पिशाचेभ्यः विदलकारीमिति विदलकारीम् यातु धानेभ्यैति यातु धानेभ्यः कण्टकीकारीमिति कण्टकीकारीम्